नमस्कारः। अधुना अहं कथं द्विदलेन अपूपं करणीयम् इति वदिष्यामि। प्रथमतः द्विदलम् आवश्यकमस्ति। द्विदलं एतस्मिन् स्थापनं करणीयं, जले स्थापनं करणीयं 40 घटिकापर्यन्तं। 40 घण्टापर्यन्तं द्विदलं स्थापनापर्यन्तं पश्चात् जलं निर्मूलनं करणीयं। जलं निर्मूलनं कृत्वा शुद्धजलेन पुनः शुद्धं करणीयं। स्थापित 40 घटिका स्थापित द्विदलं शुद्धकरणीयं शुद्धजलेन। तं पेषकयन्त्रे भरणं करणीयं। पेषणं कर्तुं पेषणेन चूर्णं भविष्यति द्विदलम्। एवं सम्पूर्णं भरणं करणीयम्। किञ्चित् जलं किञ्चित् लवणं मिश्रणं करणीयम्। किञ्चित् जलं भरणीयं। तत्पश्चात् लवणं मिश्रणं करणीयम् 1 चमसम्। उच्छिष्टफलं किञ्चित् 1 भरणीयं करणीयम्। पेषणयन्त्रे जम्बीरफलं च तस्मिन् मिश्रणं करणीयं। जम्बीरफलस्य रसं मिश्रणं करणीयम्। किञ्चित् मरीचिकं मिश्रणं करणीयं। द्विदलयुक्तमरीचिकम् अथवा हरितमरीचिकं। पेषणयन्त्रे सम्यक् पेषणं करणीयम्। एतत् पेषकयन्त्रे किञ्चित् 2 निमिषपर्यन्तं पेषणं करणीयं, मिश्रणं करणीयम्। तत्पश्चात् तैलेन चषकं लेपनं करणीयम्। तैलेन साकम् अथवा घृतसाकम् एतत् चषकं लेपनं करणीयम्। पेषकयन्त्रेण मिश्रणं चमससहायेन उत्थानं कृत्वा भरणीयं करणीयं चषके। तैलेन लेपनं कृत चषके अथवा घृतेन लेपनं कृत चषके भरणीयं करणीयम्। एतत् मिश्रणं द्विदल मरीचिकं लवण जलमिश्रित एतत् मिश्रणं भरणीयं करणीयम् एवं चषके सम्पूर्णतया। पच्यपात्रे किञ्चित् जलं
पच्यं कर्तुं भरणीं करणीयं। तस्मिन् स्थापनं करणीयं। भरणं कृत्वा द्विदल चषकपात्रं भरणीं करणीयं। तस्योपरि रक्षणं कर्तुं स्थापनीयं स्थालिकां। प्रज्वलनं करणीयं। मध्यमज्वले चुल्लिकां 20 निमिषपश्चात् एतत् सिद्धं भविष्यति। भविष्यति। तत्पश्चात् चुल्लिकां स्थगितं करणीयं। ज्वलनं स्थगितं कृत्वा स्थालिकाम् उत्थानं करणीयं। बाष्पीभविष्यति जलबाष्पं। तत्पश्चात् चषके पच्य द्विदलम् उत्थानं करणीयं चमससहायेन। एवम् आगमिष्यति। तस्योपरि घृतं किञ्चित् स्थापनं कृत्वा खाद्ययोग्यं भविष्यति। युष्माकं सम्बन्धिकानां साकम् अथवा यूयम् एकमेव खादितुं शक्यते। एवं घृतं तस्योपरि भरयित्वा खादितुं शक्यते। एतत् खादितुम् अतिपौष्टिकांशयुक्त खाद्यम् अस्ति। अतः एतत् द्विदलेन अपूपम् अत्यन्त उपयुक्तखाद्यं भविष्यति खादितुं भोजनकाले। अतः एतदासीत् मम द्विदलेन अपूपकरणीय विधानं। नमस्कारः सर्वेभ्यः। धन्यवादः।